त्रिलोकी रक्षाधरम निटिलचंद्रधरम तिदारम भस्मावधूलनधर गिरिराज कन्या दिव्यावलोकनधर वरदम प्रपद्ये काशीश्वरम सकलभक्तजनार्तिहारम काशीश्वरम विश्वेश्वरम प्रणतपालनभव्यवारम स्वरम विजयदानविधानधीरम गौरीश्वरम वरदः सदरम नमामि गङ्गोत्तमाङ्गकलितम् ललितम् विशालम् तम् मङ्गलम् गरलनीलगलम् ललालम् श्रीमुण्डमाल्यवलयोज्ज्वलमञ्जुलीला लक्ष्मीस्वरार्चितपदाम्बुजामवाः दारिद्र्यदुःखदहनम् गमनम् सुराणाम् दीनार्चितावदहनम् दमनम् रिपूणाम् दानम् श्रियाम् प्रणमनम् भुवनाधिपानाम् मानम् सदा वृषभवा हनुमान मामः श्रीकृष्णचन्द्रशरणम् रमणम् भवान्या सस्वत्रपन्नभरणम् करणधराया संसारभारहरणम् करुणम् वरेण्यम् सन्तापदापकरणम् करवैश्वर्यम् चण्डीपि चण्डिलवितुण्डधृताभिषेकम् श्रीकार्तिकेयकलनृत्यकलावलोकम् नन्दीश्वरस्य वरवाद्य महोत्सवाद्य सोल्लासहासि गिरिजं गिरिशं तमीडे मोहिनी निविडरागभरूपगूढम् योगेश्वरेश्वरहृदम् भुजवासरासम् सम्मोहनम् गिरसुताञ्चितचन्द्रचूडम् श्रीविश्वनाथमधिनाथमुपैमि नित्यम् आपद्विनश्यति समृद्यति सर्वसम्पत् विघ्ना प्रयान्ति विलयम् शुभमभ्युदेति योग्याङ्गनाभिरनुतोत्तमपुत्रलाभो विश्वेश्वरस्तवमिमा पठतो जनस्य वन्दे विमोत्तमनिगच्छति पूर्णमेति स्वस्थम् ृजादितमुपैति गृहम् प्रवाशी विद्याय सो विजय इष्टसमस्तलाभः सम्पद्यतेऽस्य पठनात् स्तवनस्य सर्वम् कन्यावरं सुलभते पठनादमुष्य स्तोत्रस्य धनवृद्धिशुकम् समीक्षन् किं च प्रसीदति विभुः परमो दयालुः श्रीविश्वनाथ यशम् भजदोष्यशाम्बः काशीपीठादिनाथेन शङ्कराचार्य विष्णुना महेश्वरेण ग्रथिता स्तोत्रमालाशिवार्पिता महेश्वरेण ग्रथिता स्तोत्रमालाशिवार्पिता।
महेशं भ्रजति गिरिनिभाचारचन्द्रावतंसं रतनाकल्पोजलाङ्गं परसुमृगवराभीतिहस्तं प्रसन्नं पदमाशीनं समन्तास्तजममर्गणैर्व्याघ्रकृत्तिं वशानं विश्वाद्यं विश्ववन्द्यं निखिलवयहरं पञ्च